नारायणं पद्मभवं वसिष्ठं शक्तिं च तः पुत्रपराशरं च व्यासं शुकं गौडपदं महान्तं गोविन्दयोगीन्द्रमदाशेषं श्रीशङ्कराचार्यमथा च पद्मं पादं च हस्तामलकं च शेषं तं त्रोटकं वातिककारमन्यात् अस्माद्गुरुन् सन्ततमानतोऽस्मि श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतो वन्दे भगवन्तौ पुनः पुनः यद्वारे निखिलानि लिम्पपरिषत् सिद्धिं विधत्ते निशं श्रीमाचैलसितं जगद्गुरुपदं नत्वात्मतृप्तिं गताः लोकाज्ञानपयोधपाटनदुरं श्रीशङ्करं शर्मदं ब्रह्मानन्द सरस्वतीं गुरुप